विना व्यं कटेशम् ननाथो न नाथ सदा वयं कटेशम् स्मरामि स्मरामि हरे व्यङ्कटेश प्रसीद प्रसीद प्रियं व्यङ्कटेश प्रयच्छ प्रयच्छ ஸ்ரீமதே ராமானுஜாய நமக சுப்பிரபாத்தம் துயில் எழுப்புதல் என்னை ராமானுஜமுனி சபா திருமுற்றத்து அடியார்குழாங்களுக்கு சபா சார்பாக அநேக தெரிவித்துக் கொள்கிறோம் ஸ்ரீ பட்டர் அருளிசெய்தீதிர்வேதிகாரத்னா सोवाहेतोसरभसदियां सौम्यनारायणस्य आदर्श त्वं सोऽर्ध्वपुण्ड्राननानां सा गोष्ठी न शुकयति निधि सम्पदां राजदानी प्रतिवादिभयङ्करमन्ननरुलिय श्रीयतिराजमङ्गलम् कुर्वन्नुपविशद्भाष्यं जगद्रक्षां करोति यः பரதந்த்ராய பாஷ்யகாராய மங்களம் வேதார்த்த சங்கரகம் ஸ்ரீபாஷ்யம் முதலான தமது நூல்களிலே உபனிஷத் வாக்கியங்களுக்கு உரை எழுதி உலகை இரட்சிப்பவராய் கருணைக்கு வசப்பட்டவரான ஸ்ரீ பாஷ்யக்காரருக்கு மங்களம் விளைக்க ஸ்ரீமதே ராமானுஜாய நமக ஆழ்வார் எம்பெருமானார் ஜீயர் திருவடிகளே சரணம் ेवम्भूतमत्कैङ्कर्यप्राप्त्युपायतया अवक्लिप्तसमस्तवस्तुविहीनोऽपि अनन्ततद्विरोधि पापाक्रान्तोऽपि अनन्तमदपचारयुक्तोऽपि अनन्तमदीयापचारयुक्तोऽपि अनन्तसह्यापचारयुक्तोऽपि एतत् कार्यकारणभूतानादिविपरीताहङ्कारविमूढात्मस्वभावोऽपि एतदुभयकार्यकारणभूतानादिविपरीतवासना सम्बद्धोऽपि एतदनुगुणप्रकृतिविशेषसम्बद्धोऽपि एतन्मूलाध्यात्मिकाधिभौतिकाधिदैविक सुख दुःख तथेतु तदितरोपेक्षणीय विषयानुभव ज्ञान सङ्कोचरूपमच्चरणारविन्दयुगणैकान्तिक परभक्ति परज्ञान परमभक्ति विघ्न प्रतिहतोऽपि येन केनापि प्रकारेण द्वयवत्तात्वम् केवलम् मदीययैव दयया निःशेषविनष्टसहेतुकमच्चरणारविन्दयुगणैकान्तिकात्यन्तिक का। परभक्ति परज्ञान परमभक्ति विघ्नः मत्प्रसादलब्धमच्चरणारविन्दयुगळैकात्यन्तिक मत का। परभक्ति परज्ञान परमभक्तिः देव साक्षात्कृत यथावस्थित मत्स्वरूप गुणविभूतिलीलोपकरणविस्तारः अपरोक्ष सिद्धमन्येयं यत मदास्यैक स्वभावात्मस्वरूपः मदेकानुभवः

धिदैविक दुःखविघ्नगन्धरहितस्त्वम् द्वयमर्थानुसन्धानेन सह सदैवम् वक्ता यावच्छरीरपातम् अत्रैव श्रीरङ्गे सुखास्व श्रीमते रामानुजाय नमः पञ्चाङ्गश्रवणम् श्रीगोविन्द गोविन्दः गो अस्य भगवतः महापुरुषस्य श्रीविष्णोराज्ञया महा श्री प्रवर्तमानस्य आद्यब्रह्मणः द्वितीयपरार्थे श्रीश्वेतवराहकल्पे वैवस्वत मन्वन्तरे तमे कलियुके प्रथमे बाते जम्बूद्वीबे बारदवर्षे बरदघण्टे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्धमाने व्यवहारिके षष्ट्याः संवत्सराणां मध्ये क्रोतिनाम संवत्सरे दक्षिणायने कृष्णभक्षे वर्षऋतौ कन्यामासे द्वितीयाम् अस्यां सुबदितौ गुरुवासर युक्तायाम् उत्तरप्रोष्ठपदानक्षत्र युक्तायां श्रीविष्णुयोग श्रीविष्णुकरणशुभयोग शुभकरणुण विशेषेण विशिष्टायाम् अस्यां शुभदितौ श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपम् अद्य करिष्ये श्रीमते रामानुजाय नमः ஆழ்வார் எம்பெருமானார் ஜீயர் திருவடிகளே சரணம்